अर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् याभिर्विभूतिभिर्लोकान् इमं स्वं व्याप्य तिष्ठसि इमं प्राप्य तिष्ठसि कथं विद्यामहं योगिं स्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया चिन्त्योऽसि भगवन्मया वित्योऽसि भगवन्मया विस्तरेणात्मनो योगम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण भूयः कथय तृप्तिर्हि विस्तरेणात्मनो योगम् विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् शान्ति देवव्रता देवान् श्रीभगवानुवाच अन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च अहं हि सर्वयज्ञानां भोक्ता च आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः वृष्णीनाम् इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि तेजस्तेजस्विनामहम् पितॄणामर्यमा चास्मि रुद्राणां शङ्करश्चास्मि समं तेषु यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहम् वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहौ व्यासः कवीनामुशना कविः पुरोदसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः रुद्राणां महर्षयः सप्त पूर्वे चत्वारो मनवस्थता महर्षीणां भृगुरहं गिरामस्म्येकमक्षरम् यज्ञानां जपयज्ञोऽस्मि देवानामस्मि स्थावराणां हिमालयः वृष्णीनां वासुदेवो अश्वत्थः सर्ववृक्षाणां महर्षि
अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः मुनीनामप्यहं व्यासः सिद्धा मुनीनामप्यहौ व्यासः सिद्धानां कपिलो मुनिः उच्चैः विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि गन्धर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहम् पितॄणामर्यमा चास्मि यमः संयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि मेरुशिखरिणामहं रामशस्त्रभृतामहं जशानामकरश्चास्मि तेजस्तेजस्विनामहं स्रोतसामस्मि जाह्नवी स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मम भूतमहेश्वर सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन न तदस्ति विना यस्यात् मम भूतमहेश्वर अध्यात्मविद्याविद्यानां वृष्णीनां अध्यात्मविद्याविद्यानां वादप्रवदतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च त्वमेव दाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहं भूतानामस्मि चेतना उद्भवश्च भविष्यताम् कीर्तिश्रीर्वाक्च नारीणां मृत्युश्चाहमर्जुन स्मृतिर्मेधा धृतिः क्षमा त्रैविद्या मां स्मृतिर्मेधा धृतिः क्षमा बृहत्साम तथा साम्नां गायत्री छन्दसामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः मासानां मार्गशीर्षोऽहं देवानामस्मि वासवः ऋतूनां कुसुमाकरः पितॄणामर्यमा चास्मि तेजस्तेजस्विनामहं द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम्
मौनं चैवास्मि गुह्यानां वादः प्रवदतामहं ज्ञानं ज्ञानवतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं यच्चापि सर्वभूतानां कालः कलयतामहं वृष्णीनां वासुदेवोऽस्मि। बीजं तदहमर्जुन बीजं तदहमर्जुन न तदस्ति विना यस्यात् न तदस्ति विना यस्य मम भूतमहि मया भूतं चराचरं वक्तुमर्हस्य शेषेण नान्तोऽस्ति मम दिव्यानां ऋषीणां नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष दूते शतप्रोक्तः विभूतेर्विस्तरो मया। यद्यद् विभूतिमत्सत्त्वं यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंश संभवं अथवा बहुनैतेन किं ज्ञातेन तवार्जुन इष्टव्याहमिदं कृष्णम् एकांशेन मृतं जगत् तमयतामस्मि। ओम तत्सदिति ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूतियोगो नाम दशमोऽध्यायः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। ॐ श्री परमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंहितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतत् यदा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोतसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेत्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकदा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तथा ततः स विस्मयाविष्टः हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत।
अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वां सदा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं ऋषीं च सर्वानुरगांश दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्दरूपं नान्तन्न मद्यं न पुनस्तवातिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रहस्तं किरीटिनं गदिनं चक्रिणं च तेजोराशिं द्रष्टुमहं तेजोराशिं किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलर्कद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परन्निधानं त्वमव्यय शाश्वत धर्मगोप्ता सनातनस्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुतासवक्त्रं स्वतेजसा विश्वमिदन्तपन्तं द्यावा पृथिव्योरितमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वा त्वतं रूपमुदग्रवेगं लोकत्रयं प्रव्यतितं महात्मन् अमीहित्वा सुरसङ्गा विशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्गाः सुवन्दित्वां सुदिभिः पुष्कलाभिः रुद्रादित्यो वसवो ये च साध्याः विश्वेश्विनो मरुत सूक्ष्मभाष्य गन्धर्वयक्षासुरसिद्धसङ्गाः वीक्षन्ति त्वां विस्मिताश्चैव सर्वे रूपं महते बहुवक्त्रनेत्रं महाबाहो बहुबाहूरुपातं बहुदरं बहुदंष्ट्राकराळम् दृष्ट्वा लोका प्रव्यतितास्तताहं नभस्पृशं दीप्तमनेकवर्णं याताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यतितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो दंष्ट्राकराळानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने च लभे च शर्म प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्गैः भीष्मो द्रोणसूतपुत्रस्तथासौ सहास्मतीयैरभियोध्यमुख्यैः पत्राणि मे त्वरमाणा विशन्ति दंष्ट्राकराळानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यदा नदीनां बहवोऽम्बुवेगाः समुद्रमेवापि मुखाद्रवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राण्यभिविज्वलन्ति यदा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तथापि वक्त्राणि समृद्धवेगाः लेलिह्यसेग्रसमानः समन्तात् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं वासस्तवोग्रा प्रतपन्ति विष्णो आख्याहि मे को भवानुग्ररूपः नमोऽस्तु देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृत्तः लोकान् समाहर्तुमितः प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिता प्रत्यनीकेषु योताः तस्मात् त्वमुद्दिष्ट यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धं मयैवैते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयत्रदं च कर्णन् तदान्यान् अभियोत वीरान् मया हता स्वाज्जगिमा व्यतिष्ठा युध्यस्व चेतासि रणे सपत्नान् सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्य भूय एवाह कृष्णं सगद्गतं भीत प्रणम्य अर्जुन उवाच स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यद्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन न मेरन्महात्मन् गरीयसे ब्राह्मणोऽप्याति कर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परन्निधानं वेत्तासि वेद्यं च परं च धाम त्वया तदो विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापते स्वां प्रपितामहश्च
नमो नमस्ते सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् ततः पृष्ठतस्ते नमोऽस्तु ते सर्वद एव सर्व अनन्दवीर्यामिदमिक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानन्तवेतं मया प्रमादात् प्रणयेन वापि यच्चावहासात्तमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोतवाप्यच्युत तत्समक्षं तक्षामये त्वामहमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न त्वत्समोऽभ्यस्य दिह कुतोऽन्यः लोकत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिताय कायं प्रसादये त्वामहमीशमीड्यं पितेव पुत्रस्य सखेव सख्युः प्रिय प्रियार्यार्हसि देव सोढुम् अदृष्टपूर्वं हृषिदोऽस्मि दृष्ट्वा भयेन च प्रव्यतितं मनो मे नमो नमस्ते सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् ततः पृष्ठतस्ते नमोऽस्तु ते सर्वद एव सर्व अनन्तवीर्यामितविक्रमस्तु विक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानन्तवेतं मया प्रमादात् प्रणयेन वापि यच्चावहासार्थमसकृतोऽसि विहारशय्यासनभोजनेषु एकोतवाप्यच्युत तत्समक्षं तक्षामये त्वामहमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न त्वत्समोऽभ्यह्यदिह कुतोऽन्यः लोकत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिताय कायं प्रसादये त्वामहमीशमीड्यं पितेव पुत्रस्य सखेव सख्युः प्रिय प्रियार्यार्हसि देव सोढुम् अदृष्टपूर्वं हृषिदोऽस्मि दृष्टा भयेन च प्रव्यतितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते सञ्जय उवाच भगवानुवाच मया प्रसन्नेन तव अर्जुने तं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेदयज्ञात् येनैन दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपं शक्यमहन्त्रलोके द्रष्टुं त्वदन्येन यन्मे त्वदन्येन न दृष्टपूर्वं प्रवीर माते व्यथा मा च विमूढभावः दृष्ट्वा रूपं घोरमे दृङ्ममेदं व्यभेदभिप्रीतमना पुनस्त्वं तदेव मे रूपमितं प्रपश्य सञ्जय उवाच इत्यर्जुन वासुदेवः ततोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास सबीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृद्धः सचेता प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमितं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेज्जया शक्य एवं विदो दृष्टं दृष्टवानसि मय्यता भक्त्या त्वनन्यया शक्यः अहमेवं विदोर्जन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमः मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेदि पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः।
ॐ श्री परमात्मने नमः। अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ता तमामताः। ये त्वक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहविद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मन आधस्त्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वा न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छान्तुं धनञ्जय अभ्यासेऽप्यसमर्थोषि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यसक्तोषि कर्तुं मध्योगमार्षितः सर्वकर्मफलत्यागः त्यतः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानौ विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पिता मनो बुद्धिः यो मदभक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयद्वेगैः मुक्तो यः स च मे प्रियः अनपेक्षा शुचिर्दक्ष उदासीनो गतव्यथः सर्वारम्भ परित्यागी यो मदभक्तः स मे प्रियः यो न रुष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टा येन केनचित् अनिकेतः स्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धधाना मत्परमाः भक्तास्तेऽतीव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम द्वादशोऽध्यायः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। ओम श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञ विभाग योगः। श्री भगवानुवाच इदं शरीरं कौन्तेय चेतनमित्यभिधीयते एतद् यो वेति तं प्राहुः क्षेत्रज्ञ इति तत्विदः क्षेत्रज्ञक्षापि मा विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयो ज्ञानं यत्तज्ञानं मम तक्षेत्र यक्षदृक्ष यद्विकारि यदच्छयत् स च यो यत्प्रभावच्च तत्समासेन मे शृणु
ऋषिभिर्भक्ता गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदै चैव हेतुमद्भिर्विनिच्छिदैः महाभूतन्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेतर्गोचराः इच्छाद्वेष सुखं दुःखं सङ्गातचेतनाधृतिः एतच्चेतं समासेन सविकारमुदाहृतम् अमानित्वमतं वित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं धैर्यमत् विनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषान् दर्शनम् असक्तिरनभिस्वङ्गः पुत्रधारगृहादिषु नित्यं च समसिद्धत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणि विविक्तदेशसेवित्वम् अरतिर्जन संसदे अध्यात्मज्ञान नित्यत्वं तत्त्वज्ञानार्थ दर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञाने यततोऽन्यथा ज्ञेयै यत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्न च दुच्यते सर्वदा पाणिपादं तद् सर्वतोक्षिशिरोमुखं सर्वदसुरितिमल्लोके सर्वमावृत्तस्तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणगुणभोक्तृ च बहिरन्त च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तद् विज्ञेयं दूरस्थं चान्दिके च तद् अविभक्तं च भूतेषु विभक्तमवचस्थितं भूतभर्तृ च तज्ज्ञेयं गृहस्नु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति चेतं सदा ज्ञानं ज्ञेयं चोक्तं समासदः मद्भक्तये तद्विज्ञाय मद्भावयोपपद्यते पुरुषं प्रकृतिं पुरुषं चैव विध्यनादि उभावपि विकारां च गुणां चैव वित्ति प्रकृति संभवान् कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुष प्रकृतिस्थोकी भुङ्क्ते पुरुष सुख दुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थोकी भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोस्य सतसत्यो जन्मसु उपदृष्टान् मन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तः परमात्मेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः यथा इति य एवं वेत्ति पुरुषं प्रकृतिं स गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽपि जायते ध्यानेन आत्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये तेवं जानन्तः श्रुत्वान्येऽपि उपासते तेऽपि चादितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्चायते किञ्चित् सत्त्वं तावज्जङ्गमम् इति चेतनं संयोगात् तद्विद्धि भरतर्षभ सर्वभूतेषु समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यन्तं यः पश्यति च पश्यति समं पश्यन् सर्वत्र समवस्थितमीश्वरं न किनस्त्यात्मनात्मानं ततो याति पराङ्गतिं प्रकृतैश्च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं च पश्यति यथा भूतपृथक् भावम् एकस्तमन् पश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति निलिप्यते यथा सर्वगतं सूक्ष्मात् आकाशं नोपलिप्यते सर्वत्र अवस्थितो देहे तदात्मा नोपलिप्यते यथा प्रकाश्यति एकः कृष्णलोकमिमं रविः चेत्रं क्षेत्री तथा कृष्णं प्रकाश्यति भारत चेत्रं चेतनयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु प्रमुखविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र विभाग योगो नाम त्रयोदशोऽध्यायः
सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचक। ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः गुणत्रय विभाग योगः। श्री भगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। इदं ज्ञानमुपाश्रित्य मम साधर्ममागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भव सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्त्याः तासां ब्रह्ममहद्योनिः अहं बीजप्रदपिता। सत्वं रजस्तम इति गुणप्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। यत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् निबध्न सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। रजो रागात्मक विद्धि तृष्णासङ्गसमुद्भवम् निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। यत्र सत्वं निर्मलत्वात् यत्र तत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। रजो रागात्मक विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं तमस् तज्ज्ञानज विद्धि तृष्णासङ्गसमुद्भवं मोहनं सर्वदेहिनां प्रमादलस्य निद्राभिः तन्निबध्नाति भारत। सत्वं सुखे सञ्जयते रजकर्मणि भारत। सत्वं सुखे सञ्जयते रजकर्मणि भारत। ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत। रजस्तमश्चाधिभूय सत्वं भवति भारत। रजसत्वं तमश्चैव तमसत्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाशोपजायते ज्ञाने यथा तथा विज्ञात् विवृतं सत्त्वमित्युत। लोभप्रकृतिरारम्भः कर्मणामस्मस्पृहा रजस्येतानि जायन्ते विवृते भरतर्षभ। अप्रकाशो प्रवृद्धि च प्रमादो मोहमेव च। तमस्येतानि जायन्ते विवृते कुरुनन्दन। यथा सत्त्वे प्रवृत्ते तु प्रलये याति देहभृत् ततो तमविदान् लोकान् अमलान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तदा प्रलयेन तमसि मूढयोनिषु जायते। कर्मण सुकृतस्याहुः मोहनं सर्वदेहिनां कर्मण सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं। सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च। प्रमादमोहो तमसः भवतो ज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्थाः मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्थाः अतो गच्छन्ति तामसाः। नान्ये गुणेभ्यः कर्तारं यथा तिष्ठान् पश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधि गच्छति। गुणानेतान् तीर्थैत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तो मृदुमश्नुते। श्री अर्जुन उवाच कैर्लिङ्गैत्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचार कथं चैतान् त्रिगुणानति वर्तते। श्री भगवान् उवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि न निवृत्तानि तद्वेष्टि संवृत्तानि न निवृत्तानि काङ्क्षति। उदासीनः गुणयोर्न विचाल्यते गुणा वर्तन्ते इत्येव यो वतिष्ठति नेङ्गते। समदुःख सुख स्वस्थक समलोष्टास्म काञ्चनक तुल्य प्रिया प्रियो धीरः तुल्य निन्दात्म संस्तुतिकी मानापमानयो तुल्यः तुल्यो मित्रारिपक्षयोः। सर्वारम्भ परित्यागे गुणातीतत्व उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीतैतान् ब्रह्मभूयाय कल्पते। ब्रह्मणोऽपि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य धर्मस्य सुखस्थैकमूलस्य
कान्तिकश्च च। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशोऽध्यायः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचक। ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः पुरुषोत्तम योगः। श्री भगवानुवाच ऊर्ध्वमूलमथ शाकम् अश्वत्थं प्राहुरव्ययम् छन्दांस्यस्य पर्णानि यस्तवेद च वेदविद् अथ चोर्ध्वं प्रसुता तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अथ च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चातिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्मरिमार्गितव्यं यस्मिन् गतानि निवर्तन्ति भूयः तमेव चात्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणे निर्माणमोकजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्मुक्तः सुखदुःखसंज्ञैके गच्छन्ति मूढपदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांसो जीवलोके जीवभूत सनातनः मनसष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरे यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि शय्यानि वायुर्गन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितौ वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनः चैवं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽपि कृतात्मानः नैनं पश्यन्ति चेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामा विश्वच भूतानि धारयाम्यहमोजसा पुष्णामि सौषधि सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाप्यन्नं चतुर्विधं सर्वस्य चाकं कृति सन्निविष्टः मत्तः स्मृतिर्ज्ञानपपोहनं च वेदे च सर्वे अहमेव वेद्यः वेदान्तकृतवेदविदेव चाहं द्वामिमो पुरुषो लोके सरक्षाक्षरमक्षरं सरक्षर्वाणि भूतानि गूढस्थोऽक्षरमुच्यते उत्तमपुरुषत्वन्यः परमात्मेत्युदाकृतः यो लोकत्रयमाविश्य विपत्यव्य ईश्वरः यस्मात् चरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदेश प्रथितपुरुषोत्तमः यो मामेव सम्मूढः जानाति पुरुषोत्तमं स सर्वभजति मां सर्वभावेन भारत इति गुह्यतं शास्त्रं यतमुक्तमया नघ एतमुक्तमया नघ एतच्चेत्रं समासे एतद्बुद्ध्वा बुद्धिमान् एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृतश्च भारत। ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचक। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलं तेजः क्षमा धृतिः शौचम् अद्रोगो नातिमानिता भवन्ति सम्पदन् दैवी अभिजातस्य भारत तम्भो दर्पोऽभिमानश्च क्रोधपारुष्यमेव च अज्ञानं चापि चादस्य पार्थसम्पदमासुरीं दैवी सम्पत् विमोक्षाय निबन्धा आसुरीमता मा शुचौ सम्पदन् दैवी अभिजातोऽसि पाण्डव
द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्नुग्रकर्माणः क्षयाय जगदो हितम् तभमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः कामोपभोगप्रमाः एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामपोहार्थम् अन्यायेनार्थसञ्जयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापराणवि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽपि जनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः स्तब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञस्ते तम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्भं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽप्यसूयकाः तानहं द्विषदः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्ति धमाङ्गतिम् त्रिविधं नरकस्येदं द्वारनाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्त कौन्तेय तमोद्वारस्त्रिभिर्नरक आचरत्यात्मनः श्रेयः ततो याति परां गतिम् तस्मात् शास्त्रं प्रमाणं शास्त्र करेक्ट भगिनी यशास्त्र विधिमुत्सृज्य अद्वा भगिनी तप्पु यशास्त्र विधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रं विधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भागयोगो नाम षोडशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ सप्तदशोऽध्यायः श्रद्धात्रय विभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमागो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु
सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सक यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणां चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः तम्बाहङ्कारसंयुक्ताः कामरागबलान्विताः हर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तशरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञतपस्तथा दानं तेषां भेदमिमं शृणु आयुस्सत्त्वबलारोग्यसुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्याः आहाराः सात्विकप्रियाः त्वं ललवनातुष्णरोषविदानः राजसस्येष्टाः दुःखशोगामयप्रदाः यादयां गदरसं पूदिपरीषितं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्ताय तु फलं सम्भातमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं विधिहीनमसृष्टानं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञपूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनःप्रसादसौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानस उच्यते श्रद्धया परया तप्तं तपस्तप्तं कृतं च यत् तपस्तत्रिविधन्नरैः तपस्तत्त्रिविधन्नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमान पूजार्थं तपोदम्बेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवं यत् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतं दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत् प्रत्युपकारार्थं फलमुत्तिष्य वा पुनः दीयते राजसमुदाहृतम् अदेशकाले यद्दानम् अपात्रेभ्य च दीयते असत्कृत्तमवज्ञानं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधस्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादो मित्युदाहृत्य यज्ञतान तपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां सदिध्यनभिसन्धाय फलै यज्ञतपः क्रियाः दानक्रिया च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः यज्ञे तान सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा शब्दः पार्थ उच्यते यज्ञे तपसि दाने च स्थितिः सदिति शोच्यते कर्म चैव तदर्थेयं सदित्यवाभिधीयते अश्रद्धया हुदं दप्तं तपस्तप्तं कृतं च यत् असत् उच्यते पार्थ न च तत् प्रेत्यनो इह
ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ अष्टादशोऽध्यायः। मोक्षसंन्यासयोगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं, त्यागस्य च हृषीकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां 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 कर्मणां न्यासम् काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः। सर्वकर्मफलत्यागं प्रागुस्त्यागौ विचक्षणाः। त्याज्यं दोषवदितेगे कर्म प्रागुर्मनीषिणः। यज्ञदान तपः कर्म न त्याज्यमिति चापरे, निश्चयं शृणु मे तत्र त्यागे भरतसत्तम। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। यज्ञदान तपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञोदान तपश्चैव पापनानि मनीषिणाम्। एतानपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मदमुत्तमम्। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते। मोहात् तस्य परित्यागः तामसः परिकीर्तितः। दुःखमित्येव यत् कर्म कायक्लेशभयात् त्यजेत्, स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत् कर्म नियतं क्रियते अर्जुन, सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः। न द्वेष्टि कुशलं कर्म कुशलेनानुसज्जते। त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः। यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। अनिष्टमिष्टम् इष्टं च त्रिविधः कर्म न फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे, साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणां। शरीरवाङ्मनोभिर्यत् करेक्ट भगिनी? yes correct शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरक। न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः। यस्य नाहङ्कृतो भावः बुद्धिर्यस्य न लिप्यते। हत्वापि स इमान् लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना। कर्म कर्तेति त्रिविधः कर्म संग्रहः। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः। प्रोच्यते गुणसंख्याने यथा वच्छृणुतानपि। Did I miss any sloka Bhagini? yes correct no I didn't. Okay. सर्वभूतेषु येनैकं भावमव्ययमीक्षते, अविभक्तं च विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। पृथक्त्वेन तु तज्ज्ञानं नानाभावान् पृथक्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं। यत् कृष्णवदे कस्मिन् कार्ये सत्तमहैतुकम् अद्वार्तवद पञ्च तत्तामसमुदाकृतं। नियतं सङ्गरहितम् अरागत्वेषदकृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते।
यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तत्राजसमुदाकृतम् अनुबन्धं क्षयं हिंसाम् अनपेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गोऽहंवादी धृत्युत्साहसमन्वितः सिद्धयो निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोगान्वितः कर्ता ताम् राजसपरिकीर्तितः अयुक्तः प्राकृतस्तब्धः षटो नैष्कृतिकोलशः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धे भेदं धृते चैव गुणतस्त्रिविधं शृणु प्रोच्यमाणमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी बुद्धिः अधर्मं धर्ममिति या मन्यसे तमसावृता सर्वार्थान् विपरीतां च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेन व्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधाः धृतिः सा पार्थ तामसी सुखं द्विधानिं त्रिविधं शृणु मे परदर्शभ अभ्यासात् रमते यत्र दुःखान्तन्निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसं स्मृतं यदग्रे नानुबन्धे च सुखमोहनमात्मनः निद्रालस्य प्रमादोक्तं तत्तामसमुदाहृतं न ददस्ति पृथिव्या वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदेभिर्स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तपः शौचं शान्तिरार्जवमेव च ज्ञानविज्ञानमास्तिक्यं ज्ञानविज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजं ऋषिगौरक्ष्यवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिर्लभते नरक स्वकर्मनिरतसिद्धिं यथा विन्दति तच्छृणु श्रेयान् यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमर्भ्यश्च सिद्धिं विन्दति मानवः श्रेयान् स्वकर्मो विगुणः परधर्मा स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषं सगजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमां
सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तः धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषव्युधस्य च विविक्तसेवी लघ्वाशी यतवा कायमानसकं ध्यानयोगपरो नित्यम् वैराग्यं समुपाश्रितः अहङ्कारं बलं गर्भं कामं क्रोधं परिग्रहं विमुच्य निर्मम शान्तः ब्रह्मभूयाय कल्पते ब्रह्मभूत प्रसन्नात्मा न शोचति न काङ्क्षति समं सर्वेषु भूतेषु मद्भक्तिर्लभते परां भक्त्या मामपि जानाति यावाञ्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा सर्वकर्माणपि सदा कुर्वाणो मत्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेदसा सर्वकर्माणि मयि सन्न्यस्य मत्परः चेदसा सर्वकर्माणि मयि सन्न्यस्य मत्परः चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्त सततं भव मच्चित्त सर्वदुर्गाणि मत्प्रसादात् तरिष्यति अथ चेत्त्वमहङ्कारात् न श्रोष्यसि विनक्ष्यसि अदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिं त्वां नियोक्ष्यति प्रकृतिं सर्वकर्मान् स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वसोऽपि तत् ईश्वरः सर्वभूतानां हृदेशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया विमृशैतशेषेण यथेच्छसि तथा कुरु गुह्यतरं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तः मध्याजी मां नमस्कुरु मामे वैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः इति ते न तपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां योऽभ्यसूयति य इदं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामेवैष्यत्य संशयः न च तस्मान् मनुष्येषु कच्चिन्मे प्रियकृत्तमः भवित्तान च मे तस्मात् अन्यः प्रियतरो भुवि अध्येष्यते च य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मितिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तशुभालोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेदसा कच्चिदज्ञानसम्मोहः प्रनष्टस्थे धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादान् मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव
सञ्जय उवाच इत्यहं वासुदेवस्य पाठस्य च महात्मनः संवादमिममश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् एतत् गुह्यमहं परम् योगं योगेश्वरात् कृष्णात् साक्षात् कथय तत्स्वयं राजन् संस्मृत्य संवादमिमम् अद्भुतं केशवार्जुनयोः पुण्यं कृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् कृष्यामि च पुनः पुनः यत्र योगेश्वरो कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः धृतराष्ट्र धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वद सञ्जयः हरिः ओम् कृष्णार्पणमस्तु हरिः ओम् धन्यवादः भगिनी नैस् भगिनी धन्यवादः भगिनी थैंक यू भगिनी धन्यवादः धन्यवादः Can I end my meeting? Can I end the meeting, Bhagini? Please end. Chandra Bhagini. Meeting end பண்ணிடுங்க. yes